य एनं वेत्ति हन्तारै यच्चैनं मन्यते हतम् उभौ तौ न विजानीतो नायं हन्ति न हन्यते य एनं वेत्ति हन्तारै यच्चैनं मन्यते हतम् उभौ तौ न विजानीतो नायं हन्ते न हन्यते य एनं वेत्ति हन्तारै यच्चैनं मन्यते हतम् उभौ तौ न विजानीतो नायं हन्ति न हन्यते य एनं वेत्ति हन्तारै यश्चैनं